श्री विष्णु कवचम। हरिः ॐ। अस्य श्री विष्णु कवच स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगहृद्यां निगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौत्सुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरिसूर्यक्षणं सहारवक्षस्थल शोभिकौस्तुभं नमामि विष्णुं शीर्षा चतुर्भुजम्। ॐ पूर्वतो मा हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वसः ऊर्ध्वमे नन्दनी पातु अधस्ता सारङ्गभृत् सदा पादो भातु सरोजाङ्गी अङ्गे पादु जनार्दनः जानुनी मे जगन्नाथ उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुच्छिं राक्षसमर्दनः दामोदरं मे हृदयं वक्ष पातु नृकेसरी करो मे कालियारातिः भुजो भक्तार्धिभञ्जनः कण्ठकालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः अस्यं दशास्य हन्ताव्यात् नेत्रे मे पदलोचनः भुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः माशेषसायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाराग्निज्वरेभ्यो मा आपद्भ्यवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मा पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परम् त्रिसन्ध्यं यः पठेत् शुद्धः सर्वत्र विजयी भवेत्। इति श्री विष्णुकवचस्तोत्रं सम्पूर्णम्। हरिः ॐ। अस्य श्री विष्णुकवचस्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगहृद्यां निगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौत्सुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरिसूर्यक्षणं सहारवक्षस्थल शोभिकौस्तुभं नमामि विष्णुं शीर्षा चतुर्भुजम्। ॐ पूर्वतो मा हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वसः ऊर्ध्वमे नन्दनी पातु अधस्ता सारङ्गभृत् सदा पादो भातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथ उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुच्छिं राक्षसमर्दनः दामोदरं मे हृदयं वक्ष पातु नृकेसरी करो मे कालियारातिः भुजो भक्तार्धिभञ्जनः कण्ठकालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः अस्यं दशास्य हन्ताव्यात् नेत्रे मे पदलोचनः भुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः माशेषसायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाराग्निज्वरेभ्यो मा आपद्भ्यवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मा पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात्परश्चाक्षरं परम्। त्रिसन्ध्यं यः पठेत् शुद्धः सर्वत्र विजयी भवेत्। इति श्री विष्णुकवचस्तोत्रं सम्पूर्णम्। हरिः ॐ। अस्य श्री विष्णुकवचस्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगहृद्यां निगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौत्सुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरिसूर्यक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मा हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वसः ऊर्ध्वमे नन्दनी पातु अधस्ता सारङ्गभृत् सदा पादो भातु सरोजाङ्गी अङ्गे पादु जनार्दनः जानुनी मे जगन्नाथ उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुच्छिं राक्षसमर्दनः दामोदरं मे हृदयं वक्ष पातु नृकेसरी करो मे कालियारातिः भुजो भक्तार्धिभञ्जनः कण्ठकालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः अस्यं दशास्य हन्ताव्यात् नेत्रे मे पदलोचनः भुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः माशेषसायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाराग्निज्वरेभ्यो मा आपद्भवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मा पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम्। एवं जजाप तत्काले स्यात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेत् शुद्धः सर्वत्र विजयी भवेत्। इति श्री विष्णुकवचस्तोत्रं सम्पूर्णम्। हरिः ॐ। अस्य श्री विष्णुकवचस्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगहृद्यां निगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौत्सुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरिसूर्यक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मा हरिः पातु पश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वसः ऊर्ध्वमे नन्दनी पातु अधस्ता सारङ्गभृत् सदा पादो भातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथ उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुच्छिं राक्षसमर्दनः दामोदरं मे हृदयं वक्ष पातु नृकेसरी करो मे कालियारातिः भुजो भक्तार्धिभञ्जनः कण्ठकालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः अस्यं दशास्य हन्ताव्यात् नेत्रे मे पदलोचनः भुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः माशेषसायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाराग्निज्वरेभ्यो मा आपद्भवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मा पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं। सर्वरोगप्रशमनं सर्वशत्रुविनाशनम्। एवं जजाप तत्काले स्यात्परश्चाक्षरं परं। त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। इति श्री विष्णुकवचस्तोत्रं सम्पूर्णम्। हरिः ॐ। अस्य श्री विष्णुकवचस्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगहृद्यां निगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौत्सुभोभासिताङ्गं पुण्योपेतं पुण्डरीकायकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरिसूर्यक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शीर्षा चतुर्भुजम्। ॐ पूर्वतो मा हरिः पातु पश्चात् श्रीसदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वसः ऊर्ध्वमे नन्दनी पातु अधस्ता सारङ्गभृत्सदा पादो भातु सरोजाङ्गी अङ्गे पादु जनार्दनः जानुनी मे जगन्नाथ उरु पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुच्छिं राक्षसमर्दनः दामोदरं मे हृदयं वक्ष पातु नृकेसरी करो मे कालियारातिः भुजो भक्तार्धिभञ्जनः कण्ठकालाम्बुदश्यामः स्कन्धो मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः अस्यं दशास्य हन्ताव्यात् नेत्रे मे पदलोचनः भुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः माशेषसायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाराग्निज्वरेभ्यो मा आपद्भ्यवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मा पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम्। एवं जजाप तत्काले स्यात्परश्चाक्षरं परं। त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। इति श्री विष्णुकवचस्तोत्रं सम्पूर्णम्। हरिः ॐ।